Chapter 5, Sloka 10. Brahmanyadhaya karmani, Brahmanyadhaya karmani, Brahmanyadhaya karmani, Sangam tyaktva karoti yah, Sangam tyaktva karoti yah, Sangam tyaktva karoti yah, Brahmanyadhaya karmani, Sangam tyaktva karoti yah, ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः, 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 लिप्यते न स पापेन, लिप्यते न स पापेन, लिप्यते न स पापेन, पद्मपत्रमिवाम्भसा, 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 लिप्यते न स पापेन, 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 पद्मपत्रमिवाम्भसा, ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः, लिप्यते न स पापेन, पद्मपत्रमिवाम्भसा। Please like and share this video, because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.